क्षेत्राणि सहस्रान् सपत्नान् क्रीडाया अहं देवयजयाशमान् भूयासम् क्रीडा धेनुः सह वत्सान् आगादूर्जम् दुहानापयसा प्रपीना सागोहनेन हविशोतगो स्मागो आगाय आक्रियमाणे मन्त्रयतः सर्वपूरुषा इति वा सर्वपुरुषा सर्वपूरुषा पुरुषः अनन्तरं यजमानः उत्तमो भक्षयति सर्वेषाम् अन्ते यजमानस्य भवान् भक्षयित्वा पुनस्वीकार्य अत्रैव भवतु अनन्तरं भक्षणानन्तरं हस्तौ हस्तं प्रक्षाल्य तत्र सर्वात्मानः सर्वगणाः निवेदितवन्तः जीवात्मे पुण्याय भवता पृथिवी माता उपमां माता पृथिवी
अच्युतपादाग्नेयेदोच्युतमनाम् वक्ता नादृश्यश्च प्रतिदृश्यश्च
यादृशः प्रेषः तादृशः मन्त्रः आद्वर्यम् अनु सः किम् आश्रयः किमर्थं तस्य केवलम् एकं पदं किञ्च तत्रापि लज्जते विष्णुप्रियमानास्ते गणेश
सूर्यो देवतान् नमयतु ततः पृथिव्या अद्युत्थितः तेन सहस्रकाण्डेन द्विषन्तकं शोचयामसि द्विषन्ते घोषोचतु घोषते मोहकोशचम् सम्मदस्व सम्मदस्व अगन्न श्रावय श्रोषक श्रोषक सुखादेव्याहोदृपे स्वस्ति मांसे उक्तेन वारिण आचर्य आग्नेय पुनः पत्नी सिंहादिष्यन्तः आग्नेयः उदकमण्डलम् आचरस्थालिं चादाय श्रीमूर्त्रे प्रेक्ष्यते मातरम् आह्वयति श्रीमाया पशुमसी पशुमान्
देवानां प्रति देवानां प्रति అదా
आगामिनि समयेषः एतौ आदुर्यो अन्यतो एकः यः आदौ आगमिष्यति सः आदुर्यो, यः अनन्तरम् आगमिष्यति सः इदानीं स्वीकरोतु वा भवते पुनः अन्यत् अन्त अत्रैव अस्ति Gracias.
चातुर्मासोमः मेहागच्छतु यज्ञपरिराशिषात् यजमानभागम् प्राश्नाति पत्नी विद्या शिष्यते కొంచెం చింపారు కొంచెం చింపి దాంట్లో సగం ఉంది అది చట్టంగా చూసాను బాగుందా